मम प्रियाः देशवासिनः नमस्कारः। कोरोना कालखण्डे अस्मिन् अशेष विश्वम् अनेकानि परिवर्तनानि सम्मुखीकरोति। अद्य यदा 2 गज की दूरी इति अनिवार्या आवश्यकता संवृत्ता तदा अमुना एव संकटकालेन कुटुम्बसदस्यान् परस्परं संयोजयितुं मितः सामीप्यं स्थापयितुं च महत् कार्यमपि कृतम्। परं च एतावत् दीर्घकालपर्यन्तं सम्भूय वासः केन प्रकारेण स्थेयं, कालः कथं यापनीयः, प्रत्येकमपि क्षणः प्रसन्नताप्रदः केन प्रकारेण स्यात् एवं अनेकानि कुटुम्बानि काठिन्यानि अन्वभवन्। अस्य कारणमासीत् यत् अस्मदीयाः याः परम्पराः आसन्, कुटुम्बे याः संस्कार सरिद्रूपेण प्रवहन्ति स्म, तासाम् अभावः अनुभूयते। एवं प्रतीयते यद् अनेकेषु कुटुम्बेषु एतत् सर्वं समाप्तम्। तथा च एतस्मात् कारणात् सति तदभावे एतत् संकटकालस्य यापनमपि कुटुम्बानां कृते किञ्चित् कठिनतरं सञ्जातम्। अपि च तस्मिन् अन्यतरं महत्त्वपूर्ण वृत्तं किमासीत्, प्रत्येकमपि कुटुम्बे कश्चन वरिष्ठः कुटुम्बज्येष्ठाः जनाः च कथाः श्रावयन्ति स्म। तथा च गृहे नवीनां प्रेरणाम्, अभिनवां च ऊर्जां पूरयन्ति स्म। वयं नूनमिदम् अनुभूतवन्तः स्युः यत् अस्मदीयैः पूर्वजैः याः विधाः प्रवर्तिताः ताः अद्यापि कियत्यः महत्त्वपूर्णाः सन्ति। एताश्च यदा नैव प्रवर्तन्ते तर्हि कियत् नैयून्यम् अनुभूयते। एतादृशी एव अन्यतमा विधा, यथा मया उक्तं, स्टोरी टेलिंग, कथा कथनस्य कला वर्तते। सखायाः कथानाम् इतिहासः तावानेव प्राचीनः यावती मानव सभ्यता। Where there is a soul, there is a story. कथाः जनानां रचनात्मकपक्षं, संवेदनापक्षं च समक्षम् आनयन्ति, तौ च प्रकटयन्ति। कथायाः शक्तिम् अनुभवितुम् ईह्यते चेत् तर्हि काचित् जननी यदा स्वीयं शिशुं शाययितुं वा भोजनं खादयितुं कथां श्रावयन्ती भवति तदा पश्यतु। अहं स्वीयजीवनस्य सुदीर्घकालपर्यन्तं परिव्राजकरूपेण आसम्। परिव्रजनमेव मम जीवनमासीत्। प्रतिदिनं नवीनः ग्रामः, नूतनाः जनाः, नवानि कुटुम्बानि। परं च यदाहं परिवारेषु गच्छामि स्म तदा बालैः साकम् अवश्यमेव सम्भाष्ये स्म। तथा च कदाचित् तु बालान् कथयामि स्म यत् एवं तर्हि मां काञ्चित् कथां श्रावयतु। तदा आश्चर्यान्वितः अभवं यत् बालाः मां कथयन्तः आसन्, नैव पितृव्य कथां नैव, वयं तु विनोदकणिकां श्रावयिष्यामः। तथा च मामपि ते एतदेव कथयन्ति स्म यत् पितृव्य भवान् अस्मान् विनोदकणिकां श्रावयतु। अर्थात् तेषु कथायाः किञ्चित् अभिज्ञानमेव नासीत्। अधिकांशतया तेषां जीवनं विनोदकणिकासु एव समाहितमासीत्। सखायाः भारतस्य कथाकथनस्य आहोस्वित् कथयन्तु किस्सा गोयी इति कथावर्णनस्य समृद्धा परंपरा वर्तते। वयं गौरवम् अनुभवामः यद्वयं तस्य देशस्य वासिनः यत्र हितोपदेशस्य, पंचतन्त्रस्य च परंपरा प्रवर्तते, यत्र कथासु पशुपक्षिणाम्, अप्सरसां च काल्पनिकं विश्वं विरचितं, येन हि विवेकस्य, बुद्धिमत्तायाः वृत्तानि सरलतया अवगमयितुं शक्यन्ते। अस्माकं संस्कृतौ कथानां परंपराः प्रावर्तन्त। एषा धार्मिक कथानां कथनस्य प्राचीनाः पद्धतिः वर्तते। अस्यां कथाकालक्षेपमपि समाविष्टम्। अस्माकं परंपरासु विभिन्नाः लोककथाः प्रचलिताः सन्ति। केरल तमिलनाडु राज्ययोः कथा श्रावणस्य बहुरोचिका पद्धतिरस्ति। एषा विल्लुपाट् कथ्यते। अस्यां कथायाः संगीतस्य च सुबहु आकर्षकं सामञ्जस्यं भवति। भारते कठपुतली इति काष्ठपुत्तलिकानां जीवन्ती परंपरा अपि वर्तते। एतेषु दिनेषु विज्ञानेन, विज्ञानकथाभिश्च सम्बद्धानां कथानां कथाकथनस्य च विधा लोकप्रिया जायते। अहमवलोकयामि यद् अनेके जनाः किस्सा गोयी इति कथाकथनस्य कलाम् अग्रे वर्धयितुं प्रशंसनीयान् प्राथमिकप्रयासान् आचरन्ति। अहं गाथास्टोरी.in सदृश्याः वेबसाइट अन्तर्जालवाहिकायाः विषयिणीं सूचनां प्राप्नवम्, याम् अमरव्यासः अन्यजनैः सम्भूय प्रचालयति। अमरव्यासः अहमदाबाद स्थितात् IIM इंडियन इंस्टीट्यूट ऑफ मैनेजमेंट संस्थानात् MBA पदवीं प्राप्य विदेशान् प्रयातः, ततश्च प्रत्यागतः। साम्प्रतं सः बेंगलुरु नगरे निवसति। सत्यवकाशे कथा संबद्धम् एवं प्रकारकं रोचक कार्यं करोति।
केचन एतादृशाः प्रयासाः अपि सन्ति ये ग्रामीणभारतस्य कथाः अतितरां प्रचालयन्ति। वैशाली व्यवहारे देशपाण्डे सदृशाः अनेके जनाः सन्ति ये एताः कथाः मराठी भाषायाम् अपि लोकप्रियाः विदधति। चेन्नई नगरस्य श्री विद्यावीर राघवन अपि अस्माकं संस्कृत्या सम्बद्धानां कथानां प्रचारणार्थं प्रसारणार्थं च कटिबद्धः। तत्रैव कथालयः द इंडियन स्टोरी टेलिंग नेटवर्क चेति अन्तर्जालपुटद्वयमपि क्षेत्रेऽस्मिन् विशिष्टं कार्यं करोति। गीता रामानुजन वर्यया kathalai.org इत्यस्मिन् जालपुटे कथाः केन्द्रीकृताः। तत्रैव द इंडियन स्टोरी टेलिंग नेटवर्क माध्यमेन अपि विभिन्नानां नगराणां स्टोरी टेलर्स इति कथावक्तॄणां श्रृंखला निर्मीयमाना अस्ति। बेंगलुरौ एकः विक्रम श्रीधरः अस्ति यः बापू सम्बद्धाभ्यः कथाभ्यः उत्साहितः। अन्येपि जनाः क्षेत्रेऽस्मिन् कार्यरताः स्युः। भवन्तः अवश्यं तेषां विषये प्रचार माध्यमेषु लिखन्तु। अद्य अस्माभिः सह बेंगलुरुतः स्टोरी टेलिंग सोसाइटी इति समवायतः भगिनी अपर्णा अथरे अन्याश्च सदस्याः युक्ताः सन्ति। आगच्छन्तु ताभिः सह संवादं कुर्मः, जानीमः च तासाम् अनुभवान्। प्रधानमन्त्री: हरि ओम। अपर्णा: नमस्कारः आदरणीय प्रधानमंत्री महोदय, कथमस्ति भवान्? प्रधानमंत्री: अहम कुशली, भवती कथमस्ति? अपर्णा: कुशलिनी अस्मि महोदय। प्रप्रथमम् अहं बेंगलोर स्टोरी टेलिंग सोसाइटी समवाय पक्षतः धन्यवाद भावं प्रकटयामि, यतोहि भवान् मादृशाः अत्र आहूय अस्मादृशीभिः कलाकर्तृभिः सह भवान् संवादं कुर्वन् अस्ति। मया श्रुतं समग्र अपि कार्यगणः तत्र भवत्या सह समुपस्थितः। सत्यं सत्यं महोदय, तर्हि सम्यक् भविष्यति यदि भवती स्वगणस्य परिचयं कारयिष्यति। अनेन मनोगतम् इति कार्यक्रमस्य श्रोतारः अपि परिचिताः भविष्यन्ति यत् भवतीभिः कथं बृहदभियानं प्रचाल्यमानमस्ति। अपर्णा: महोदय, मम नाम अपर्णा आथ्रेया। अहं बालद्वयस्य जननी, भारतीय वायुसेनाधिकारिणः पत्नी चास्मि, तथा चैका पैशनेट स्टोरी टेलर इति भावुकाः कथाप्रवाचिका अस्मि। महोदय, कथाकथनस्य आरम्भः 15 वर्षेभ्यः प्राक् आरब्धः। यदाहं सॉफ्टवेयर उद्योगे कार्यनिरता आसम्, तदाहं CSR योजनायां स्वैच्छिककार्यार्थं यदा गता, तदा सहस्रशो बालेभ्यः कथामाध्यमेन शिक्षाप्रदानस्य अवसरः प्राप्तः। तथा चैषा कथा यामहं श्रावयन्ती आसम् तां मम पितामहीतः श्रुतवती। परं च यदा कथां शृण्वन्तः बालाः यां प्रसन्नताम् अहं तेषाम् आननोपरि अपश्यम्, किं कथयेयं, कियन्तः ते स्मेराननाः आसन्। तस्मिन्नेव समये अहं निर्णीतवती यत् कथाकथनं मदीय जीवनस्य लक्ष्यमेकं नूनं भविष्यति। महोदय, प्रधानमंत्री: भवत्याः गणे तत्र काः काः सन्ति? मया सह अस्ति शैलजा संपत् महोदया। शैलजा: नमस्कारः श्रीमन्। प्रधानमंत्री: नमो नमः शैलजा। अहं शैलजा संपत् वदामि। पूर्वम् अहं शिक्षिका आसम्। तदनन्तरं यदा मम सन्ततयः ज्येष्ठाः अभवन्, तदा अहं नाट्यमञ्चनकर्मणि संलग्ना अभवम्। एवं अन्ततः कथाकथने सर्वथा सन्तुष्टा अभवम्। धन्यवादः। मया सह सौम्या अस्ति। सौम्या: नमस्कारः महोदय। प्रधानमंत्री: नमस्ते, अहं सौम्या श्रीनिवासन। अहं मनोवैज्ञानिका अस्मि। यदाहं कार्यं करोमि बालैः वृद्धैः सह तत्र कथाभिः मनुष्यवर्तिनः नवरसान् जागरयितुं यते चर्चामपि करोमि। हीलिंग एंड ट्रांसफॉर्मेटिव स्टोरी टेलिंग इति उपचार परिवर्तनयुतानां कथानां कथनं मम लक्ष्यम्। अपर्णा: महोदय नमस्ते। प्रधानमंत्री: नमो नमः। मम नाम अपर्णा जयशंकरः। यद्यपि मम सौभाग्यमस्ति यदहं स्वीयैः मातामह पितामहेत्यादिभिः सह देशेऽस्मिन् पोषिता वर्धिता च अभवम्, अतः गीता पुराण रामायण कथाः प्रतिरात्रिन्यासरूपेण प्राप्ताः। पुनः बेंगलोर स्टोरी टेलिंग सोसाइटी सदृशा संस्था अस्ति, अतः मया तु कथा प्रवाचिकया एव भाव्यमासीत्। मया सह मम सहयोगिनी लावण्या प्रसादः अस्ति। प्रधानमंत्री: लावण्ये नमस्ते। लावण्या: नमो नमः महोदय। अहम एका विद्युत अभियंत्री, या सम्प्रति कथा प्रवाचिका अजायत। महोदय, स्वपितामह मुखेन कथाः शृण्वन्ती अहं ज्येष्ठा अभवम्। अहं वयोवृद्धैः सह कार्यं करोमि। मम विशिष्टा रूट्स नाम्नी परियोजना अस्ति, यस्यां तेषां जीवनाधारिताः
कथाः निर्मातुं तेषां कुटुम्बिभ्यः सहयोगं करोमि। लावण्या महोदये, भवत्यै कोटिशः वर्धापनानि। यथा भवत्या कथितं, मयापि एकवारं मनोगतमिति कार्यक्रमे निवेदितमासीत् यत् भवतां परिवारे मातामह पितामहादयः सन्ति तर्हि तेषां तासां च बाल्यकालवार्ताः कथाश्च पृच्छन्तु, अथ च तस्य छायाङ्कनं ध्वन्यङ्कनं वा कुर्वन्तु, एतत् महल्लाभाय च भविष्यति इति अहम् उक्तवान्। प्रमुदितोऽस्मि यत् भवतीभिः सर्वाभिः स्वपरिचयः उक्तः, तत्रापि भवतीनां कला वक्तृत्वकौशलं च प्रशंसार्हे स्तः। अल्पशब्दैः उत्तमरीत्या च परिचयं दातुं सर्वाः अपि वर्धापयामि। लावण्या, धन्यवादः महोदय, धन्यवादः। प्रधानमन्त्री, इदानीं ये श्रोतारः सन्ति मनोगतमिति कार्यक्रमस्य तेषामपि मनः स्यात् कथा श्रवणस्य। किमहं निवेदयितुं शक्नोमि यत् भवत्यः एकं द्वे वा कथयन्तु? अपर्णा जयशंकरः, अवश्यं महोदय, इदं तु सौभाग्यम् अस्माकं। तर्हि आयान्तु, कथां शृणुमः एकस्य नृपस्य। नृपस्य नाम आसीत् कृष्णदेवरायः, राज्यस्य च नाम आसीत् विजयनगरम्। राजा तु अस्माकं गुणवान् आसीत्। यदि तस्य दोषः कथनीयः एव अस्ति तर्हि सः आसीत् मन्त्रिणा तेनालीरामेण सह तस्य अगाध प्रेम। द्वितीयं च भोजनप्रीतिः। नृपः प्रतिदिनं भोजनस्य कृते व्यग्रः प्रतीक्षारतः भवति स्म। यत् अद्य किमपि स्वादिष्टं निर्मितं स्यात्, परं प्रतिदिनं पाचकः तस्मै अरुचिकरं शाकं यथा कौशातकी, लौकी, तुरई, कद्दू, टिण्डा इत्यादिकं भोजयति स्म। एवं हि एकस्मिन् दिवसे नृपः भोजनं कुर्वन् स्थालिकाम् अक्षिपत्, पाचकं च आदिशत्, श्वः रुचिकरं शाकं करोतु, अन्यथा मृत्युदण्डं घोषयिष्यामि। पाचकः भयभीतः जातः। इदानीं नूतनेभ्यः शाकेभ्यः कुत्र गच्छेत्? सः धावन् तेनालीरामणस्य पार्श्वे अगच्छत्, वृत्तं च न्यवेदयत्। श्रुत्वा तेनालीरामणः उपायम् अकथयत्। अग्रिमे दिवसे मध्याह्नभोजनाय आगतेन नृपेण पाचकः आहूतः। किम् अद्य नूतनं स्वादिष्टं च निर्मितम्, अथवा मृत्युदण्डं घोषयेयम्? भीतेन पाचकेन शीघ्रं स्थालिका सज्जीकृता, उष्णं भोजनं च परिवेशितम्। स्थालिकायां नूतनं शाकम् आसीत्। उत्साहितः नृपः किञ्चित् शाकम् आस्वादितवान्। अहो बाढं, कीदृशं शाकं! न तुरयीति शाकम् इवं स्वादरहितं, न च कुष्माण्डवत् मिष्टम्। पाचकेन याः सामग्र्यः स्थापिताः ताः सम्यक्तया जाताः। अङ्गुलीः लिह्यमानेन नृपेण पाचक आहूतः। पृष्टश्च, किं शाकम् इदम्? अस्य नाम किम्? यथा शिक्षितः आसीत् तथैव उत्तरितवान् पाचकः। महाराज, एतत् मुकुटधारी बेङ्गन् इति कीटवृन्ताकः अस्ति। प्रभो, भवादृशः एषः अपि शाकानां नृपः अस्ति, अतः अन्यैः शाकैः एतस्मै किरीटः प्रदत्तः। नृपः प्रसन्नः अभवत्। घोषणां च कृतवान् यत् अद्यारभ्य अहं किरीटवृन्ताकस्य एव शाकं खादिष्यामि। अथ न केवलम् अहम्, अपि तु अस्माकं राज्ये सर्वत्र वृन्ताकस्य एव शाकं भविष्यति, अन्यशाकं नैव। नृपः, प्रजाः च प्रसन्नाः। अर्थात् आदौ तु सर्वे प्रसन्नाः, परं काले गते सति प्रसन्नताया विषयः अपगतः। एकस्मिन् गृहे वृन्ताकस्य पिष्टं तु अन्यस्मिन् वृन्ताकस्य भर्जितशाकम्, एकस्य गृहे कत्ते इत्यस्य सांभरि तु अन्यस्य गृहे वाङ्गी भात इति। एकः एव वृन्ताकः कति रूपाणि धरेत्? शनैः शनैः नृपः अपि श्रान्तः जातः। प्रतिदिनं वृन्ताकः। एवम् एकस्मिन् दिवसे पुनः पाचकम् आहूय उक्तवान्, तर्जितवान् च, कः भवन्तम् अकथयत् यत् वृन्ताकस्य शिरसि किरीटः अस्ति? इतः परं राज्येऽस्मिन् कोऽपि वृन्ताकं न भक्षयति। श्वः आरभ्य वृन्ताकम् अतिरिच्य यं कमपि शाकं करोतु, परम् अवधीयताम्, वृन्ताकः न भवेत्, यथा आज्ञापयति महाराज इति उक्त्वा पाचकः साक्षात् तेनालीरमणस्य पार्श्वे आगच्छत्। तस्य पादयोः प्रणिपत्य उक्तवान्, महोदय, धन्यवादः, भवान् मम प्राणान् रक्षितवान्। भवतः युक्त्या इदानीं नृपाय यं कमपि शाकं भोजयितुं शक्नोमि। तेनालीरमणः हसन् अकथयत्, यः नृपं तोषयितुं न शक्नुयात् सः कीदृशः मन्त्री इति। एवं प्रकारेण नृपस्य, कृष्णदेवरायस्य मन्त्रिणः तेनालीरमणस्य च कथाः निरन्तरं प्रवर्तमानाः सन्ति। जनाः अपि शृण्वन्तः भवन्ति। धन्यवादः। प्रधानमन्त्री, भवत्याः कथने तथा स्पष्टता आसीत्, सूक्ष्मीक्षिका आसीत्। चिन्तयामि बालः, वृद्धः वा यः कोऽपि श्रोष्यति सर्वदा स्मरिष्यति।
सम्यक्तया प्रतिपादितम्। संयोगाद्देशे पोषणमासः चलति, अथ भवत्या श्राविता कथा अपि भोजन संबद्धा वर्तते। निश्चयेन भवत्यः कथाप्रवाचिकाः अन्येपि ये कथा कथयितारः सन्ति। वयं कथं देशस्य युवजनान् महापुरुषाणां मातॄणां भगिनीनां जीवनगाथाभिः सह योक्तुं शक्नुमः। कथाशास्त्रं कथं प्रचारयितुं शक्नुमः। प्रतिगृहम् उत्तमकथाकथनम्, उत्तमकथाः बालेभ्यः श्रावणम् उक्तम् एतत् जनजीवनाय सम्पद्भवतु। कथम् एतत् वातावरण निर्माणं स्यात्, अस्यां दिशि मिलित्वा कार्यं करणीयम्। परमहं भवतीभिः सह संवादं कुर्वन् प्रसन्नः अस्मि। अहं भवतीभ्यः नैकाः शुभकामनाः प्रयच्छामि। धन्यवादः। समूहस्वरः धन्यवादाः महोदय। कथामाध्यमेन संस्कार सरित् अग्रे वर्धयन्तीनाम् आसां भगिनीनां वक्तव्यानि अस्माभिः श्रुतानि। अहं यदा ताभिः साकं दूरभाषेण सम्भाषमाणः आसम्, एतावत् दीर्घं सम्भाषणम् आसीत्, तदा मया अनुभूतं यत् मन की बात इत्यत्र समयसीमा वर्तते, अतः ताभिः साकं मया यद् भाषितं तानि सर्वाणि वृत्तानि नरेन्द्र मोदी ऐप् इत्यत्र स्थापयिष्यामि। पूर्णाः कथा अवश्यं तत्र श्रूयन्ताम्। साम्प्रतं प्रसारणेऽस्मिन् केवलं लघ्वंशः एव भवतां समक्षं प्रस्तुतः। अहं साग्रहं कथयिष्यामि यत् कुटुम्बे प्रतिसप्ताहं भवन्तः कथानां कृते किञ्चित् कालं निष्कासयन्तु। आहोस्वित् एवमपि कर्तुं शक्यते यत् परिवारस्य प्रतिसदस्यं प्रतिसप्ताहं विषयमेकं निर्धारयन्तु। यथा करुणा अस्ति, संवेदनशीलता अस्ति, पराक्रमः वा त्यागः वा शौर्यं, कञ्चन एकं भावं परिवारस्य सर्वेपि सदस्याः तस्मिन् सप्ताहे एकमेव विषयोपरि सर्वेपि कथां मृगयिष्यन्ति। तथा च परिवारस्य सर्वे जनाः सम्भूय एकैकां कथां कथयिष्यन्ति। भवन्तः वीक्षिष्यन्ते यत् परिवारे अनुसन्धानस्य कियान् बृहत् निधिः भविष्यति। अनुसन्धानस्य कियत् सुचारुकार्यं भविष्यति। प्रत्येकमपि कियन्तं महान्तं आनन्दम् अनुभविष्यति। तथा च कुटुम्बे नूतनः प्राणसञ्चारः, नवीना चोर्जा आगमिष्यतः। एवमेव वयम् अपरमेकं कार्यं कर्तुं शक्नुमः। अहं कथाश्रावकान् सर्वान् साग्रहं कथयिष्यामि यद् वयं स्वाधीनतायाः 75-वर्षपूर्तिम् आयोजयिष्यामः। किं वयम् अस्मदीयासु कथासु पूर्णायाः दासतायाः कालखण्डस्य यावत्यः प्रेरकघटनाः सन्ति ताः कथासु प्रचारयितुं शक्नुमः। विशेषेण 750-अष्टादशशततमवर्षतः 740-ऊनविंशशततमवर्षपर्यन्तं प्रत्येकमपि लघु बृहत् घटनाभिः सम्प्रति अस्मदीयां नूतन सन्ततिं कथामाध्यमेन परिचितां कर्तुं शक्नुमः। विश्वसिमि यत् भवन्तः अवश्यं कार्यमिदं करिष्यन्ति। कथाकथनस्य एषा कला देशे समधिका सुदृढ़ा भवेत्, अधिकतरं प्रचारिता स्यात्, सहजा च तिष्ठेत्। अतः आयान्तु वयं सम्भूय सर्वे प्रयतामहि। मम प्रियाः देशवासिनः, आगच्छन्तु। कथानां संसारात् सम्प्रति वयं 7 समुद्राणां पारे चलाम। स्वरमिमं शृण्वन्तु। नमस्ते भ्रातरः भगिन्यश्च, मम नाम सेदु देमबेले अस्ति। अहं वेस्ट अफ्रीका पश्चिम अफ्रीका द्वीपस्य माली इति अन्यतमदेशवासी अस्मि। अहं फेब्रुवरी मासे भारत यात्रा अवसरे बृहत्तमे कुम्भमेलके धार्मिकोत्सवे सहभागित्वं निर्वोढुम् अवसरं लब्धवान्। मह्यम् अयम् अतितरां गर्वविषयः। मह्यम् अवसरप्रदानार्थं श्री नरेन्द्र मोदी महोदयाय भूरिशो धन्यवादः। कुम्भमेलके सहभागी भूय अतितरां सुखम् अनुभूतवान्। भारतस्य संस्कृतिं दृष्ट्वा सुबहु शिक्षणीयं प्राप्तवान्। अहं निवेदयामि यत् अस्मभ्यं पुनः भारतयात्रायाः अवसरः प्रदेयः स्यात्, येन वयम् इतः परमपि भारतविषये अवगन्तुं पारयिष्यामः। नमस्ते। प्रधानमन्त्री महोदयः, किमु अस्ति वा आनन्दप्रदं वृत्तं? तर्हि अयमासीत् माली देशस्य सेदु देमबेले। माली देशः भारतात् सुदूरं पश्चिम अफ्रीका द्वीपस्य अन्यतमः बृहत् भूमिबद्धः देशः अस्ति। सेदु देमबेले माली देशस्य कीटा नामकस्य नगरस्य सार्वजनिक विद्यालये शिक्षकः अस्ति।
सः बालकान् आङ्ग्लभाषां, सङ्गीतं, चित्रकलादि विषयान् पाठयति, शिक्षयति च। परं च तस्य अपरमेकम् अभिज्ञानमस्ति। जनाः तां मालीदेशस्य हिन्दुस्तान का बाबू इति कथयन्ति। तथा च एवं विधे संबोधने सः अतिशयं गर्वम् अनुभवति। प्रत्येकं रविवारे अपराह्नानन्तरं सः मालीदेशे होरावधिकं रेडियो कार्यक्रमं प्रस्तौति। कार्यक्रमस्य नामास्ति इंडियन फ्रीक्वेंसी ऑन बॉलीवुड सॉन्ग्स। विगतेभ्यः 23 वर्षेभ्यः सः कार्यक्रममेनं प्रसारयति। अस्य कार्यक्रमस्य अवसरे सः फ्रांस भाषया सहैव मालीदेशस्य बम्बारा इति लोकभाषायामपि स्वीयां प्रसार्यां टिप्पणीं करोति, तथा च अतितरां नाटकीयरीत्या करोति। भारतं प्रति तस्य मनसि प्रगाढं प्रेमास्ति। भारतेन साकं तस्य गहनसंयुतेः अपरमेकं कारणं यत् तस्य जन्म अपि ऑगस्ट मासे 15 दिनाङ्के अभवत्। सेदुवर्याः द्विहोरात्मकम् अपरम् एकं कार्यक्रमं सम्प्रति प्रतिरविवारं रात्रौ 9 वादने आरभत, यस्मिन् बॉलीवुड इत्यस्य पूर्णचलचित्रस्य कथां फ्रांस भाषया बम्बारा इत्यनया च श्रावयति। कदाचित् कस्यचित् भावात्मक दृश्यस्य विषये भाषमाणः सः स्वयमपि तस्य श्रोतारश्चापि युगपदेव रुदन्ति। सेदुवर्यस्य जनकः एव भारतीय संस्कृतेः विषये तं प्राबोधयत्। तस्य जनकः चलचित्र प्रेक्षागृहे कार्यनिरतः आसीत्, यत्र भारतीयानि चलचित्राणि प्रदर्शन्ते स्म। ऐषमः ऑगस्ट मासे 15 दिने सः हिंदी भाषायां दृश्याङ्कनं विधाय भारतीयानां कृते स्वतन्त्रता दिवसस्य शुभकामनाः व्याहरत्। अद्य तस्य बालाः भारतस्य राष्ट्रगानं सरलतया गायन्ति। भवन्तः एतद् दृश्याङ्कनपटलद्वयम् अवश्यम् अवलोकयन्तु, तथा च तस्य भारत प्रेमाणम् अवश्यम् अनुभवन्तु। सेदुवर्यः यदा कुम्भमेलकम् आगच्छत् तस्मिन् समये तत् प्रतिनिधिमण्डलस्य सः सदस्य आसीत्। अस्मिन् समये तम् अहम् अमिलम्। भारतस्य कृते तस्य एवं प्रकारिका संसक्तिः, स्नेहः, प्रेमा च वस्तुतस्तु अस्माकं सर्वेषां कृते अतितरां गर्वविषयः। मम प्रियाः देशवासिनः, अस्माकं देशे प्रोच्यते यद् यो भूम्याः यावत् सम्पृक्तो विद्यते सः प्रबलेऽपि चक्रवाते तावत् दार्ढ्येन स्थास्यति। कोरोना महामार्याः कठिनेऽस्मिन् समये अपि अस्माकं कृषिक्षेत्रम्, अस्माकं कृषकाश्च अस्योदाहरणरूपाः विद्यन्ते। संकटस्य कालेऽस्मिन् अस्माकं देशस्य कृषिक्षेत्रेण पुनरपि निजशक्तिः प्रदर्शिता। सखायः देशस्य कृषिक्षेत्रम्, अस्माकं कृषकाः, अस्माकं ग्रामाश्च आत्मनिर्भर भारतस्य आधाररूपाः। एते प्रबलाः भविष्यन्ति चेत् आत्मनिर्भर भारतस्य आधार संरचना सबला भविष्यति। विगते समये एतैः आत्मानं नैकेभ्यो बन्धनेभ्यो मुक्तिः प्रदत्ता। विविधाः भ्रान्तधारणाः त्रोटयितुं प्रयासः विहिता। मया नैकेषां कृषकाणां पत्राणि प्राप्यन्ते। कृषकसङ्घटनैः साकं संवादो विधीयते। ये कथयन्ति यत् कृषिक्षेत्रे नूतनायामाः उपयुज्यन्ते, कथं कृषिकर्मणि परिवर्तनानि जायन्ते। मया तेभ्यः श्रुतं यच्च अनेकेभ्यः श्रुतं तत् भवद्भ्यः श्रावयितुमिच्छामि। अद्य मनोगतम् इति प्रसारणे तेषां कृषकाणां कांश्चन विचारान् विज्ञापयामि। हरियाणा राज्यस्य सोनीपत जनपदे अस्माकं कृषक भ्राता श्री कंवर चौहानः निवसति। अमुना प्रतिपादितं यत् कथम् एकस्मिन् समये तस्मै भण्डारणस्थानात् बहिः शाकानि फलानि च विक्रेतुं काठिन्यं भवति स्म। यदि सः भण्डारणस्थलात् बहिः शाकफलानि विक्रीणाति स्म, तदा कदाचित् शाकफलानि समेत्य तदीय वाहनमपि जडीक्रियते स्म। परं 14-द्विसहस्रतमे वर्षे शाकं फलानि च एपीएमसी एक्ट इति विधेः पृथक् कृतानि। अनेन तस्मै अन्येभ्यः कृषकेभ्यः च बहुलाभः अभवत्। 4 वर्षपूर्वं तेन ग्रामस्य कृषकमित्रेण साकं कृषकोत्पादक समूहः स्थापितः। अद्य ग्रामस्य कृषकाः मधुस्तोमस्य, लघुस्तोमस्य च कृषिं कुर्वन्ति। तेषाम् उत्पादनं दिल्ल्याः आजादपुर मंडी इत्यत्र बृहत् व्यापार श्रृंखलायां साक्षात् 5 तारक भोजनावासालयेभ्यः वसतिगृहेभ्यश्च प्रेष्यते। ग्रामस्य कृषकाः अनया रीत्या प्रतिप्रहेल भूमौ प्रतिवर्षं 3 लक्षरूप्यकाधिक लाभम् अवाप्स्यन्ति। न केवलमिदमेव, अपितु अस्य ग्रामस्य 6 कृषकैः
नेट हाउस इति जालगृहं पॉली हाउस इति च निर्मीय शाकानां विविध प्रकारकोत्पादनं विधाय प्रतिप्रहेल भूमौ प्रतिवर्षं 10 लक्षतो 12 लक्ष रूप्यकाणां लाभावाप्तिः विधीयते। भवन्तः जानन्ति यद् एतेषां पार्श्वे किमस्ति पृथक्। निजशाकफलानि कुत्रचिदपि कमपि विक्रेतुं ते शक्नुवन्ति। इयमेव शक्तिः तेषां प्रगतेः आधाररूपा। इदानीम् इयमेव शक्तिः देशस्य अन्यैरपि कृषकैः अवाप्ता। न केवलं फलशाकेभ्यः एव निज कृषिक्षेत्रे यत्किमपि धान्यम् उत्पादयिष्यन्ति तद्धान्यं स्वेच्छया यत्राधिकलाभावाप्तिः स्यात् तत्र विक्रेतुं स्वतन्त्रता अधिगता अस्ति। सखायः 3-4 वर्षपूर्वमेव महाराष्ट्रे शाकफलानि एपीएमसी इत्यतो बहिः कृतानि। अनेन परिवर्तनेन कथं महाराष्ट्रस्य शाकफलोत्पादकानां कृषकाणां स्थितिः परिवर्तिता अस्योदाहरणमस्ति श्री स्वामी समर्थ फार्मर्स प्रोड्यूसर कंपनी लिमिटेड इति। अयं कृषकाणां समवायो विद्यते। पुणे नगरे मुम्बय्यां च कृषकाः साप्ताहिक विपणिं स्वयमेव चालयन्ति। अत्र विपणिषु 70 ग्रामाणां 4,400 कृषकाणाम् उत्पादनानि साक्षात् विक्लिश्यन्ते। कोऽपि मध्यस्थो नैव वर्तते। ग्रामीण युवानः साक्षात् विपणौ कृषिकर्मणि विक्रय प्रक्रियायां च सम्मिलिताः भवन्ति। अस्य साक्षात् लाभः कृषकेभ्यो भवति। ग्रामीण युवभ्यः आजीविकायां लाभावाप्तिः जायते। एकम् अन्यम् उदाहरणं तमिलनाडोः थेनी जनपदस्य वर्तते। अत्र तमिलनाडु कदली कृषकोत्पाद समवायो विद्यते। सामान्यतया तु अयं कृषकोत्पाद समवायः परं वास्तविक रूपेण कृषकैः सम्भूय स्वस्य समूहो निर्मितः। विशेष सरला व्यवस्था अस्ति। समूहस्य केवलं 5 वा 6 वर्षपूर्वं निर्मितः समूहः अनेन कृषक समूहेन लॉकडाउन इति संचाररोध समये परिपार्श्ववर्तिभ्यः ग्रामेभ्यः बृहन्मात्रायां शाकफलानि च विक्रीणीतानि। अथ च चेन्नई नगरे शाकफल संयोजनं प्रदत्तम्। भवन्तो विचारयन्तु कति युवभ्यः तैः आजीविकावसरः प्रदत्तः। रुचिकरमिदमस्ति यत् कोऽपि मध्यस्थः अस्यां प्रक्रियायां नासीत्। कृषकेभ्यो लाभः उपभोक्तृभ्यश्चापि लाभः। एवमेव लखनऊ नगरस्य विपण्यामपि मध्यस्थ जनमुक्त व्यापारं विधाय कृषकैः यथेष्ट लाभावाप्तिर्विहिता। सखायः गुजराते बनासकांठा जनपदस्य रामपुरा ग्रामे इस्माइल भ्राता कृषकः अस्ति। तदीया कथा अपि चित्ताह्लादिका अस्ति। इस्माइल भ्राता कृषिं कर्तुमिच्छति स्म, परं यथा इदानीं चिन्त्यते तथैव इस्माइल भ्रातुः कुटुम्बिनः अपि कथयन्ति स्म यदसौ कीदृशं वाचं वदति। इस्माइल भ्रातुः पिता कृषकः आसीत्, परं कृषिकर्मणि तस्मै सर्वाधिक हानिरेव भवति स्म। अतः पित्रा अपि असौ न्यक्कृतः। परं कुटुम्बिनाम् अनिच्छयापि अमुना निर्धारितं यदसौ कृषिम् एव करिष्यति। इस्माइल भ्रात्रा विचारितमासीत् यत् कृषिकर्म हानिपरमेवास्ति इति धारणां परिवर्तयिष्यत्। तेन कृषिः आरब्धा, परं नूतन विधिना। तेन ड्रिप इति विशेष सेचन प्रक्रियया आलुकानि उत्पादितानि। अद्य इस्माइल भ्रातुः आलुकानि सविशेषं विज्ञायन्ते। सः विशेषालुकानि उत्पादयति। इस्माइल भ्राता इमानि आलुकानि साक्षात् बृहत् समवायेभ्यो विक्रीणाति। मध्यस्थानां नामैव नास्ति। परिणामः भूरि लाभावाप्तिः। इदानीं तु तेन पितुः सर्वविधं ऋणं प्रत्यावर्तितं, परिशोधितं च। सर्वाधिक हर्षस्य विषयोऽयं यदिदानीम् इस्माइल भ्राता क्षेत्रस्य शताधिकानां कृषकाणां साहाय्यमपि विदधाति, तेषां जीवनमपि परिवर्तयति। वयस्याः अधुना वयं कृषिकर्मणे यावत् आधुनिक विकल्पं दास्यामः तावत् कृषिः समेधिष्यते। कृषिकर्मणि नूतन विधयः नूतनाविष्काराश्च समाविश्यन्ते। मणिपुर वास्तव्या विजय शान्तिः अभिनव प्रयोग बलेन चर्चापथमागता। तया कमलनालेन तंतु निर्माणस्य कार्यमारब्धम्। अद्य तस्याः अभिनव प्रयोगेण कमलोत्पादने तंतुद्योगे च नूतन पथ निर्माणमभवत्। मम प्रियाः देशवासिनः, अहं भवद्भ्यः ऐतिह्य भागे नेतुमिच्छामि। शतवर्ष प्राचीना घटना अस्ति। 1919 वर्षे आङ्ग्लशासकै जलियावाला बाग स्थले निर्दोष जनानां नृशंसहत्या कृता आसीत्। नरसंहारस्य अनन्तरं 12 वर्षीयो बालकः घटनास्थलम् उपगतः। असौ प्रसन्नचित्तः चञ्चलश्च बालः, परं जलियावाला बाग स्थले तेन यद्दृष्टं तत् तदीय चिन्तनात् परमासीत्।
सः इदं विचार्य स्तब्धः आसीत् यत् कोऽपि एवं निर्दयी कथं भवितुं शक्नोति। असौ सरलो बालकः क्रोधाग्नौ दहति स्म। तस्मिन्नेव जलियावाला बाग स्थले अमुना आंग्ल शासकान् विरुद्ध्य युद्ध प्रतिज्ञा कृता। किं भवन्तो जानन्ति अहं कस्योल्लेखं करोमि? आम्, अहं वीर विक्रमस्य भगत सिंहस्य चर्चां करोमि। श्वः सेप्टेम्बर मासस्य 28 दिने वयं वीरव्रतिनो भगत सिंहस्य जयन्तीम् आमानयिष्यामः। अहं सर्वैः देशवासिभिः साकं शौर्यस्य वीरतायाश्च प्रतिमूर्तिं वीरव्रतिनं भगत सिंहं नौमि। किं भवन्तः कल्पयितुं पारयन्ति यत् एकं शासकदलं यस्य शासनं जगतः अधिसंख्यस्थलेषु आसीत्, यस्य विषये प्रोच्यते स्म यत् तेषां शासनस्य सूर्यः अस्तन्न गच्छति स्म, एतावत् शक्तिसम्पन्नं शासनं वयसा 23 वर्षीय युवकात् भयभीतं गतम्। वीरो भगत सिंहः पराक्रमेण साकं विद्यासम्पन्नः चिन्तनशीलश्चासीत्। निज जीवन चिंतां विहाय भगत सिंहेन तदीय क्रांतिवीर सहयोगिभिश्च एतावन्ति शौर्य संपन्नानि कार्याणि सम्पादितानि येषां देशस्य स्वातन्त्र्ये महत्वपूर्णं योगदानम् अवर्तत। वीरस्य भगत सिंहस्य जीवनस्य अनन्यतमा कथास्ति यदसौ समूह कार्ये विश्वसिति स्म। लाला लाजपत रायं प्रति तदीय समर्पणं भवतु उत वा चंद्रशेखर आजाद सुखदेव राजगुरुभिः समेत्य क्रांतिकारिभिः सह तस्य आत्मीयता तेभ्यः कदापि वैयक्तिक गौरवस्य महत्वं नासीत्। ते यावत् जीवितवन्तः केवलम् एकाभियानाय तदर्थमेव बलिदानं कृतं। तदभियानमासीत् भारताय अन्यायात् आंग्ल शासनाच्च मुक्तिप्रदानम्। मया नमो ऐप इत्यस्मिन् तन्त्रे हैदराबादस्य अजय एस जी वर्यस्य एका टिप्पणी पठिता। अजय वर्यः लिखति, साम्प्रतं युवानः कथं भगत सिंह सदृशं भवितुं न शक्नुवन्ति। पश्यन्तु, वयं भगत सिंहः भविष्यामो न वा, परं भगत सिंह सदृशं देशप्रेम, देशाय किमपि कर्तुं दृढेच्छा शक्तिस्तु अवश्यम् अस्माकं हृदये स्यात्। वीराय भगत सिंहाय अयमेव वास्तविक श्रद्धाञ्जलिः भविष्यति। वर्षचतुष्टय पूर्वम् अयमेव समयः अवर्तत यदा सर्जिकल स्ट्राइक इति लक्ष्य केन्द्रिताक्रमणस्य समये जगता अस्माकं वीराणां पराक्रम शौर्य निर्भीकताः दृष्टाः। अस्माकं वीरभटानाम् एकमेव लक्ष्यमासीत् यत् येन केनापि प्रकारेण मातुः भारत्याः गौरव सम्मान रक्षा भवेत्। तैः कदाचिदपि निज जीवन चिन्ता नैव कृता। ते कर्तव्यपथि दार्ढ्येन स्थिताः। अस्माभिश्च दृष्टं यत् ते विजयमवाप्य प्रत्यावर्तिताः। भारत मातुः गौरवं समेधितम्। मम प्रियाः देशवासिनः, आगामि दिनेषु वयं देशवासिनः महता जनान् स्मरिष्यामः येषां भारतस्य निर्माणे अभूतपूर्वं योगदानं वर्तते। अक्टोबर मासस्य 2 दिने अस्माकं पवित्रं प्रेरणादायकं च दिनं भवति। अयं दिवसः भारत मातुः पुत्रद्वयस्य महात्मा गान्धिनः लाल बहादुर शास्त्रिणश्च स्मरण दिवसो विद्यते। पूज्य बापू वर्यस्य विचारादर्शाश्च पूर्वापेक्षया अद्य अधिक प्रासंगिकाः विद्यन्ते। महात्मा गान्धिनो यद् आर्थिक चिन्तनमासीत्, यदि तद्भावं स्वीकृतम् अवर्तत, तत्पथम् अचलत् चेत् अद्य आत्मनिर्भर भारताभियानस्य आवश्यकता नैव अविद्यत। गान्धिनः आर्थिक चिन्तने भारतस्य प्रतिलोम समाहितमासीत्। भारतस्य सुगन्धिरासीत् बापूवर्यस्य जीवनम् अस्मान् स्मारयति यत् अस्माभिः सुनिश्चेतव्यं यदस्माकं कार्यम् ईदृशं भवेत् येन निर्धनजनस्य लाभः स्यात्। तत्रैव शास्त्रीवर्यस्य जीवनम् अस्मान् विनम्रतां सरलतां च शिक्षयति। अक्टोबर मासे 11 दिनमपि अस्मभ्यं विशेषं भवति। अस्मिन् दिने वयं भारत रत्न विभूषितस्य लोकनायक जयप्रकाशवर्यस्य जयन्त्यवसरे तं स्मरामः। अमुना लोकतांत्रिक मूल्यानां रक्षणाय महत्वपूर्णा भूमिका निर्व्युढा। वयं भारत रत्न सम्मानितस्य नानाजी देशमुखस्य जयन्त्यवसरे अक्टोबर मासे 11 दिने तस्मै स्मरणाञ्जलिं यच्छामः। नानाजी देशमुख जयप्रकाश नारायणस्य निकटस्थः आसीत्। यदा जेपी वर्यः भ्रष्टाचारं विरुध्य युध्यति स्म तदा पटनानगर्यां तस्योपरि प्राणघातक प्रहारः अभवत्। तदा नानाजी देशमुखः सम्मुखमागतः प्रहारं च स्वीकृतवान्। अनेन नानाजी वृषं व्रणितः, परमसौ जेपी वर्यस्य प्राणरक्षणे सफलो जातः।
अस्मिन् अक्टोबर मासे 12 दिने राजमातुः विजयाराजे सिन्धिया वर्येयाः अपि जयन्ती अस्ति। तया निजं सम्पूर्णमपि जीवनं जनसेवायै समर्पितम्। सा राजपरिवाराद् आसीत्। तस्याः पार्श्वे सम्पत्तिः, शक्तिः, अन्यानि संसाधनानि च पूर्णमात्रायाम् आसन्। तथापि तया निज जीवनं मातृवत् वात्सल्यभावेन जनसेवायै च समर्पितम्। तस्याः हृदयम् औदार्यपूर्णम् अवर्तत। वर्षेऽस्मिन् तस्याः जन्मशताब्दवर्ष समारोहाणां समापन दिवसः भविष्यति। तस्याः हृदयम् औदार्यपूर्णम् अवर्तत। वर्षेऽस्मिन् तस्याः जन्मशताब्दवर्ष समारोहस्य समापन दिवसः भविष्यति। यदाहं राजमातुः विषये वच्मि तदाहं भावपूर्णामेकां घटनां स्मरामि। एवं तु तेन साकं बहुकालं यावत् कार्यावसरो लब्धः। नैकाः घटनाः घटिताः, परमहम् इच्छामि यदेकां घटनाम् अत्र अवश्यं प्रकटयेम। कन्याकुमार्याः काश्मीरं यावत् वयम् एकता यात्राम् आरभ्य प्रस्थिताः। डॉक्टर मुरली मनोहर जोशी वर्यस्य नेतृत्वे यात्रा आरब्धा। डिसेम्बर जान्युआरी मासयोः शैत्यम् अवर्तत। वयं मध्यरात्रौ 12 वादने 1 वादने वा मध्यप्रदेशे ग्वालियर नगरं निकषा शिवपुरीं सम्प्राप्ताः। निवासस्थानमुपेत्य स्नानादिकं विधाय अग्रिमदिनस्य सज्जा क्रियते स्म, यतोहि आदिवसं परिश्रान्ताः वयम्। रात्रौ 2 वादने अहं स्नानादिकं विधाय निद्रायै सज्जः आसम्। केनापि द्वारि ताडनं कृतं। मया द्वारम् उद्घाटितं। दृष्टं च यद्द्वारि राजमाता उपस्थिता अस्ति। शीतकालीना रात्रिः। राजमात्रं सम्मुखं दृष्ट्वा अहं विस्मितः। मया प्रणामं विधाय पृष्टं माता अर्धरात्रौ तया उक्तं, पुत्र मोदिन्, दुग्धं पिब, इदम् उष्णमस्ति, पीत्वा शयनं करोतु। हरिद्रायुक्तं दुग्धं माता स्वयमेव आनीतवती। अस्तु, परम् आगामिनी दिने मया ज्ञातं सा न केवलं मह्यम् अपि तु अस्माकं यात्रा व्यवस्थायां ये 30-40 जनाः, येषु चालकः अपि आसन्, कार्यकर्तारश्चापि आसन्, समेभ्यः दुग्धं दत्तवती। इदमस्ति मातुः वात्सल्यम्। वात्सल्यं किं भवति? अहं तां घटनां कदापि विस्मर्तुं नैव क्षमः। इदमस्माकं सौभाग्यमस्ति यदेताभिः महद्विभूतिभिः अस्माकं भारतधरा त्याग तपस्यादिभिः सिञ्चिता अस्ति। आगच्छन्तु वयं मिलित्वा एतादृग्भारत निर्माणं करवाम, यस्मिन् महापुरुषाः गौरवमनुभवेयुः। तेषां स्वप्नानि वयं सङ्कल्पयाम। मम प्रियाः देशवासिनः, कोरोना कालखण्डेऽस्मिन् अहं पुनरेकवारं भवतः स्मारयिष्यामि, मुखावरणं नूनं धारयन्तु, मुखाच्छादकं विना बहिः नैव गच्छन्तु। 2 गज की दूरी इत्येषः नियमः भवन्तमपि भवतां कुटुम्बानि चापि संरक्षितुं शक्नोति। एते केचन नियमाः सन्ति। कोरोना संक्रमणं विरुध्य युद्धस्य आयुधानि सन्ति। प्रत्येकमपि नागरिकस्य जीवनं रक्षितुं दृढसाधनानि वर्तन्ते। तथा च वयं नैव विस्मरामः, यावत्पर्यन्तम् औषधं नैव तावत्पर्यन्तं शैथिल्यं नैव। भवन्तः स्वस्थाः तिष्ठन्तु, भवतां कुटुम्बानि स्वस्थानि भवन्तु। एताभिः शुभकामनाभिः साकं भूयांसः धन्यवादाः। नमस्कारः।